श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुर्थः सर्गः। सुकेशवृत्तान्तः। श्रुत्वागस्त्येरितं वाक्यं रामो विस्मयमागतः। कथमासीत्तु लङ्कायां सम्भवो रक्षसां पुरा। ततः शिरः कम्पयित्वा त्रेताग्निसमविग्रहम् तमगस्त्यं मुहुर्दृष्ट्वा स्मयमानोऽभ्यभाषत। भगवन् पूर्वमप्येषा लङ्कासीत् पिशितासिनां। श्रुत्वेदं भगवद्वाक्यं जातो मे विस्मयः परः। पुलस्त्यवंशादुद्भूता राक्षसा इति नः श्रुतम्। इदानीम् अन्यतश्चापि सम्भवः कीर्तितस्त्वया। रावणात् कुम्भकर्णाच्च प्रहस्ताद्विकटादपि रावणस्य च पुत्रेभ्यः किन्नु ते बलवत्तराः। क येषां पूर्वको ब्रह्मन् किन्नामा च बलोत्कटः। अपराधं च कं प्राप्य विष्णुना द्राविताः कथम्। एतद्विस्तरतः सर्वं कथयस्व ममानघ। कौतूहलमिदं मह्यं नुद भानुर्यथा तमः। राघवस्य वचः श्रुत्वा संस्कारालङ्कृतं शुभम्। ईषद्विस्मयमानस्तम् अगस्त्यः प्राह राघवम्। प्रजापतिः पुरा सृष्ट्वा ह्यपः सलिलसम्भवः। तासां गोपायने सत्त्वान् असृजत् पद्मसम्भवः। ते सत्त्वाः सत्त्वकर्तारं विनीतवदुपस्थिताः। किं कुर्म इति भाषन्तः क्षुत्पिपासाभयार्दिताः। प्रजापतिस्तु तान्याः सत्त्वानि प्रहसन्निव। आभाष्यवाचा यत्नेन रक्षध्वमिति मानदः। रक्षामेति च तत्रान्ये जक्षाम इति चापरे। भुक्षिता भुक्षितैरुक्तः ततस्तानाः भूतकृत्। रक्षामेति च यैरुक्तं राक्षसास्ते भवन्तु वः। जक्षाम इति यैरुक्तं यक्षा एव भवन्तु वः। तत्र हेतिः प्रहेतिश्च भ्रातरौ राक्षसाधिपौ। मधुकैटभसङ्काशौ बभूवतुररिन्दमौ। प्रहेतिर्धार्मिकस्तत्र तपोवनगतस्तदा। हेतिर्दारक्रियार्थे तु परं यत्नमथाकरोतु। सकालभगिनीं कन्यां भयां नाम महाभयाम्। उदावहदमेयात्मा स्वयमेव महामतिः। स तस्यां जनयामास हेती राक्षसपुङ्गवः। पुत्रं पुत्रवतां श्रेष्ठः
विद्युत्केश इति श्रुतम्। विद्युत्केशो हेतिपुत्रः स दीप्तार्कसमप्रभः व्यवर्धत महातेजाः तोयमध्य इवाम्बुजम्। स यदा यौवनं भद्रम् अनुप्राप्तो निशाचरः ततो दारक्रियां तस्य कर्तुं व्यवसितः पिता। सन्ध्यायास्तनयां सोऽथ सन्ध्यातुल्यां प्रभावतः वरयामास पुत्रार्थं हेति राक्षसपुङ्गवः। अवश्यमेव दातव्या परस्मै सेति सन्ध्यया चिन्तयित्वा सुता दत्ता विद्युत्केशाय राघव। सन्ध्यायास्तनयां लब्ध्वा विद्युत्केशो निशाचरः रमते स्म तया सार्धं पौलोम्यामघवानिव। केनचिद्वथ कालेन राम सालकटं कटा विद्युत्केशाद्गर्भमाप घनराजिरिवार्णवात्। ततः सा राक्षसी गर्भं घनगर्भसमप्रभं प्रसूता मन्दरं गत्वा गङ्गागर्भमिवाग्निजम्। तमुत्सृज्य तु सा गर्भं विद्युत्केशरतार्थिनी रेमे तु सार्धं पतिना विस्मृत्य सुतमात्मजम्। उत्कृष्टस्तु तदा गर्भः घनशब्दसमस्वनः तयोत्सृष्टः स तु शिशुः शरदर्कसमद्युतिः। निधायास्ये स्वयं मुष्टिं रुरोदशनकैस्तदा ततो वृषभमास्थाय पार्वत्या सहितः शिवः वायुमार्गेण गच्छन् वै शुश्रावरुदितस्वनम्। अपश्यदुमया सार्धं रुदन्तं राक्षसात्मजं कारुण्यभावात् पार्वत्या भवः त्रिपुरसूदनः। तं राक्षसात्मजं चक्रे मातुरेव वयः समम् अमरं चैव तं कृत्वा महादेवोऽक्षरो व्ययः। पुरमाकाशगं प्रादात् पार्वत्याः प्रियकाम्यया उमयापि वरो दत्तः राक्षसानां नृपात्मजा। सद्योपलब्धिर्गर्भस्य प्रसूतिः सद्य एव च सद्य एव वयः प्राप्तिः मातुरेव वयः समम्। ततः सुकेशो वरदानगर्वितः श्रियं प्रभोः प्राप्य हरस्य पार्श्वतः चचार सर्वत्र महान् महामतिः खगं पुरं प्राप्य पुरन्दरो यथा। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 4थः सर्गः।